वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति 40तमं सत्रम्। वयं पूर्वतने सत्रे शुद्धिकौमुदी ग्रन्थस्य 48-शततमं पृष्ठं परिशीलयन्तः आस्म। तत्र अन्ते सः प्रथमं स्थानं प्राप्तुं बहुधा प्रयतितवान् इति वाक्यं परिशील्य प्रयतितवान् इति न वक्तव्यं, प्रयत्तवान् इति वक्तव्यम् इति चिन्तनं कृतवन्तः। अद्य ततः अग्रिमं पृष्ठं परिशीलयामः। तत्र प्रथमं वाक्यम् अस्ति 49-शततमे पृष्ठे परिशीलनार्हं प्रथमं वाक्यम् अस्ति पृष्ठतः स्थितः बालकः अग्रे स्थितं नोदितवान्। अनुपङ्क्तिः अस्ति। अनुपङ्क्तौ बहवः बालकाः स्थिताः सन्ति। तत्र पृष्ठतः स्थितः बालकः अग्रे स्थितं बालकं नोदितवान्। एवं वाक्यप्रयोगः अस्ति। नोदितवान् इति न वक्तव्यम्। नुन्नवान् इति प्रयोगः वरम्। नोदितवान् न नुन्नवान् इति प्रयोगः वरम्। प्रेरणार्थकस्य नुद धातोः नुद प्रेरणे इति धातुः। तस्य धातोः क्तवतु प्रत्यये न इट्, यतः नुद धातुः अनिट् अस्ति। सर्वे जानन्ति एव केचन धातवः इट् सहिताः सेटः, अन्ये केचन इट् रहिताः अनिटः, अन्ये केचन विकल्पेन इटं प्राप्नुवन्ति वेटः इति वदामः। नुदप्रेरणे इति धातुः अस्ति, सः क्तवतु प्रत्यये इटं न प्राप्नोति। अतः नुन्नवान् इति रूपम्, अथवा नुत्तवान् इत्यपि रूपं भवति। अतः बालकः अग्रे स्थितं बालकं नुत्तवान् अथवा नुन्नवान् रूपद्वयमपि प्रयोक्तुं शक्यं। नोदितवान् इति रूपं तु ण्यन्ते स्यात्, भवितुम् अर्हति, किन्तु ण्यन्ते नाम णिजन्तरूपत्वेन भवितुम् अर्हति। ण्यन्तः रूपः अर्थः अत्र न विवक्षितः। तत्र बालकः अस्ति, तस्य पुरतः अन्यः बालकः अस्ति, तस्य एव नोदनम् एषः करोति, अन्यस्य द्वारा नोदनं न कारयति। यदि तथा कारयति ण्यन्तः अर्थः स्यात् नोदितवान् इति भवितुम् अर्हेत्। अत्र तु स्वयमेव नोदनं कृतवान् अस्ति, तस्मात् कारणात् नुत्तवान् अथवा नुन्नवान् इति प्रयोगः करणीयः। अग्रिमं वाक्यम्। अत्र क्रमशः केषुचित् वाक्येषु क्तवतु प्रत्ययान्तरूपेषु एव कुत्र वयम् अधिकं दोषं कुर्मः इति परिशील्य तादृशवाक्यानि एव संगृह्य दत्तानि सन्ति। अग्रिमं वाक्यमस्ति सः जलेन सस्यानि सिञ्चितवान्। सः जलेन सस्यानि सिञ्चितवान्।
अत्रापि सिञ्चितवान् इति न वक्तव्यं, सिक्तवान् इति प्रयोक्तव्यम्। किमर्थम् इति चेत् क्षरणार्थकः षिच धातुः, षिच क्षरणे इति धातुः अस्ति। सः धातुः अस्ति अनिट्। अतः क्तवतु प्रत्यये इटः सद्भावः नास्ति। निचि सिक्तवान् इत्यस्य निचि सेचितवान् इति स्यात्। अतः सिञ्चितवान् इति रूपं तु असाधु एव। स्वामी अस्ति, सः स्वयं जलसेचनं न करोति, सः सेवकेन जलं सेचयति। अतः सेचितवान् इति वक्तुं शक्यते, किन्तु सिञ्चितवान् इति तु न भवति। सिञ्चति इत्यत्र शे मुचादीनाम् इति सूत्रेण नुम् षिच धातुः सिञ्चति इति कथम् आगतम्? नकारः अथवा ञकारः कथम् आगतः इति चेत् आदौ तत्र नुम् आगच्छति। शप्रत्यये एव एषः नुम्, न अन्यत्र। अतः सिञ्चति इत्यादिषु नकारः अस्ति, नुम् अस्ति, नुमः पुनः भिन्न भिन्न परिवर्तनानि भवन्ति, ञकारः तत्र श्रूयते। अतः सः जलेन सस्यानि सिक्तवान् इति वाक्यस्य प्रयोगः करणीयः। दशरथः श्रीरामं सिंहासने अभिषिक्तवान्, अभिषिक्तवान् तथा प्रयोगः भवति। अग्रिमं वाक्यं परिशीलयामः। कृषिकः कूपं खनितवान्। कश्चन कृषिकः आसीत्, तस्य क्षेत्रे पर्याप्तं जलं नासीत्। तदर्थं सः कूपं खनामि इति निर्णयं कृतवान्। अनन्तरं सः कूपं खनितवान् इति वाक्यम् अस्ति। खनितवान् इति न वक्तव्यम्, खातवान् इति प्रयोक्तव्यम्। खनितवान् न खातवान्। खनितवान् इति अपशब्दः। अवधारणार्थकः खनु धातुः, खनु अवधारणे इति धातुः अस्ति उदित्। नाम खनु इत्यत्र अन्ते उकारः अस्ति। उकारः यत्र इत् अस्ति सः धातुः उदित् धातुः अस्ति। उदित्वात् क्त्वायां, क्त्वा प्रत्यये सति इड् विकल्पेन भवति। क्त्वा प्रत्ययः यदा भवति तदा इट् विकल्पेन भवति। तदा खनित्वा इत्यपि भवति, खात्वा इत्यपि भवितुम् अर्हति। विकल्पेन अस्ति इट् इति। तस्मात् यस्य विभाषा इति सूत्रेण निष्ठायाम् इटः निषेधः। निष्ठा नाम का वयं जानीमः, कृतक्तवतु निष्ठा। कृतप्रत्ययस्य क्तवतु प्रत्ययस्य निष्ठा इति एका संज्ञा अस्ति। अतः निष्ठायाम् इटः निषेधः अस्ति। जन सन खनां संझलोः इति सूत्रेण आत्वं भवति। अतः खातवान् इति रूपं भवति। खनितवान् इति रूपं तु कथमपि सिद्धं न भवति। अतः कृषिकः क्षेत्रे कूपं खातवान् इत्येव प्रयोगः करणीयः। अग्रिमं वाक्यम् अस्ति
बालकः रज्जुम् आकर्षितवान्। एतस्य वाक्यस्य प्रयोगं वयं सर्वेपि कुर्मः एव। रथोत्सवः प्रवर्तते, सर्वे भक्ताः तत्र गच्छन्ति, रथस्य रज्जुम् आकर्षन्ति, अनन्तरं वदन्ति वयं सर्वेपि रज्जुम् आकर्षितवन्तः। एवमेव बालकः रज्जुम् आकर्षितवान् इति वाक्यस्य प्रयोगः कृतः अस्ति। आकर्षितवान् इति न वक्तव्यम्, आकृष्टवान् इति प्रयोगः वरम्। आकर्षितवान् न आकृष्टवान्। स्त्री चेत् आकर्षितवती नास्ति, आकृष्टवती। किमर्थम् इति चेत् कृशधातुः कृशविलेखने सः कृशधातुः अस्ति, सः अनिट् अस्ति। अनिट्त्वात् क्तवतु प्रत्ययस्य न इट्, तस्मात् कृष्टवान् इति रूपं पुल्लिङ्गे, कृष्टवती इति रूपं स्त्रीलिङ्गे। ण्यन्ते तु कर्षितवान् इति रूपं ण्यन्ते। ण्यन्तार्थः अत्र न अभिप्रेतः। पूर्वतनं वाक्यं यदस्ति बालकः रज्जुम् आकर्षितवान् इति, अत्र प्रेरणार्थः अभिप्रेतः नास्ति। स्वयमेव गत्वा बालः रज्जुम् आकृष्टवान् अस्ति। एवमेव रथोत्सवे वयं सर्वेपि गत्वा स्वयमेव रथम् आकर्षामः, रज्जुम् आकर्षामः। अतः प्रेरणार्थकः तत्र न अभिप्रेतः भवति। तस्मात् कारणात् आकृष्टवन्तः इत्येव वक्तव्यम्। अतः बालः आकृष्टवान् इति प्रयोगः एव वरम्। विविधेषु प्रसंगेषु एतस्य प्रयोगं वयं कुर्मः एव। भगवान् श्रीकृष्णः सर्वासां गोपीनां मनः आकृष्टवान्, न तु आकर्षितवान्, आकृष्टवान्। अग्रिमं वाक्यं परिशीलयामः। सर्पः मूषकं गिलितवान्। पश्यन्तः स्मः वयं, कश्चन मूषिकः आगतः, तस्मिन्नेव समये कश्चन सर्पः अपि तत्र आगतः। सर्पः मूषकं गृहीतवान्, मुखेन सह गृहीतवान्। वयं यदा पश्यन्तः एव स्मः, तदा सः मूषकं गिलति, तत् कार्यं समाप्तं। तदा वयं वदामः सर्पः मूषकं गिलितवान्। गिलति इत्यस्य क्तवतु प्रत्यये सति गिलितवान् इति रूपं वयम् उक्तवन्तः। किन्तु गिलितवान् इति न वक्तव्यम्, गीर्णवान् इति वक्तव्यम्। एषः दोषः अपि बहूनां भाषणे श्रूयते। अस्वास्थ्य प्रसंगेषु माता पुत्राय वा पुत्र्यै वा गुलिकाम् आनीय ददाति, जलमपि ददाति, गिलतु गिलतु इति वदति। बालः वा बालिका वा गिलति। अनन्तरं माता प्रश्नं पृच्छति, गुलिकां गिलितवान् वा? बालिका चेत् गिलितवती वा इति प्रश्नं पृच्छति। वैद्यरोगी सम्भाषणं प्रदर्शयामः, तदानीमपि वदामः, भवान् लड्डुकं गिलितवान् वा? एतादृशप्रयोगाः श्रूयन्ते। गिलितवान् इति न वक्तव्यं, गीर्णवान् इति वक्तव्यम्। स्त्री चेत् गीर्णवती इति वक्तव्यम्। गिलितवान्
अथवा गिलितवती इति शब्दः अपशब्दः। गृ धातुः, गृ निगरणे इति धातुः। तस्य धातोः वस्तुतः अचि विभाषा इति रेफस्य लकारः भवति। अतः गिलति रकारस्य लकारः आगतः अस्ति, रेफस्य विकल्पेन लकारः आगतः अस्ति। अनन्तरं ऋत इद्धातोः इति सूत्रेण इकारे इकारः आगतः प्रथमं, हलिचा इति सूत्रेण इकारस्य दीर्घे सति गीर्णवान् इति रूपं भवति। तवतु प्रत्ययः गृ धातुः इकारः आगतः, तस्य दीर्घः गीर्णवान् इति रूपं भवति। वस्तुतः अयं धातुः सेट् लिङ्सिचोः आत्मनेपदेषु इति तङि नाम तङ् प्रत्ययाः आत्मनेपद प्रत्ययाः यदा भवन्ति तदा इड् विकल्पः। समः प्रतिज्ञाने इति सूत्रेण सम् इति उपसर्गस्य योगः अस्ति चेत् समुपसर्गयोगे प्रतिज्ञार्थे आत्मनेपदित्वं, तस्य धातोः प्रतिज्ञा इति यदा अर्थः भवति तदा तस्य आत्मनेपदित्वं भवति। तङि इटः विकल्पेन विधानात् यस्य विभाषा इत्यनेन निष्ठायाम् इटः निषेधः। प्रकृतम् अस्माभिः अपेक्षितं किमस्ति इति चेत् अत्र निष्ठा प्रत्ययः अस्ति, क्तवतु इति निष्ठा प्रत्ययः अस्ति। क्तवतु प्रत्यये सति इटः निषेधः अस्ति। अतः गीर्णवान् इति रूपम् इड् रहितं रूपं, गिलितवान् इति वा गिरितवान् इति वा न भवति, गीर्णवान् इति रूपं भवति। गृ निगरणे इत्येतस्य धातोः अन्यानि अपि कानिचित् रूपाणि विशिष्टानि भवन्ति। एतेषु सर्वेषु प्रसंगेषु दोषस्य संभावना अधिका अस्ति, तदर्थं विशेषतया पुनः उच्यते। तानि कानिचन यथा लृट् लकारे, गिलति इति लट् लकारे अस्ति, लृट् लकारे गरिष्यति अथवा गरीष्यति। रकारस्य लकारः विकल्पेन अस्ति, लकारः भवति चेत् गलिष्यति अथवा गलीष्यति। चत्वारि रूपाणि अभवन्। तव्यत् प्रत्ययः यदा भवति गृ धातोः तदा गलितव्यं गलीतव्यम् उभयत्रापि रकारस्य लकारः कृतः अस्ति, अथवा गरितव्यं गरीतव्यम्। अनियर् प्रत्यये सति गलनीयं तथैव गरणीयम्। लकारे सति गलनीयम् इति रूपं, न भवति चेत् गरणीयम् इति रूपम्। तुमुन् प्रत्यये सति गलितुं गलीतुं, गरितुं गरीतुं। लिट् प्रत्यये सति गरणम्। किमपि खाद्यं दीयते, सावधानं खादतु इति उच्यते, सः एवं अनुक्षणं मुखे स्थापयित्वा करोति। किं गिलनं कृतवान् इति न वक्तव्यम्। किं वक्तव्यं? गरणं कृतवान् वा इति वक्तव्यम्। निगरणं, स्वाहाकरणम् इति वदन्ति किल, निगरणं, तस्य प्रयोगः एवं करणीयः भवति। अतः
गृ धातोः प्रयोग विषये किंचित जागरूकैः भवितव्यम्। लटि गकारोत्तरम् इकारः यः श्रूयते सः उपरि दर्शितेषु रूपेषु नास्ति इत्येतम् अंशं मनसि स्थापयन्तु। लटि गकारोत्तरं नाम गिलति, गिलति गि इति आगतमस्ति, स च इकारः एतेषु रूपेषु नास्ति। लटकारे गरिष्यति इति रूपं, तव्यत् प्रत्यये सति गरितव्यम् इति रूपम्, अनियर् प्रत्यये सति गरणीयम् इति रूपम्। एवं एतेषु सर्वेषु इकारः नास्ति इति न विस्मर्तव्यम्। अग्रे सार्धैक अथवा 50-अधिकशततमं पृष्ठम् मध्यभागपर्यन्तम् आगतवन्तः एव। अग्रिमं वाक्यमस्ति जनाः शर्मवर्यं नायकत्वेन चयितवन्तः। चयितवन्तः वस्तुतः चयितवन्तः इत्यस्य अपेक्षयापि चयनितं कृतवन्तः इति वाक्यस्य प्रयोगं बहवः कुर्वन्ति, बहूनां मुखात् श्रूयते। वयं सर्वेपि मिलित्वा एकं नायकं चयनितं कुर्मः। एवं चयितवन्तः इति वा चयनितं कृतवन्तः इति वा न वक्तव्यम्। चितवन्तः इति प्रयोक्तव्यम्। चयितवन्तः इति असाधु। चयनार्थकः चिन् धातुः, चिञ्चयने इति धातुः अनिट् अस्ति। क्तवतु प्रत्यये सति चितवत् इति प्रातिपदिकरूपम्। पुंसि चितवान् इति रूपम्, स्त्रीलिंगे चितवती इति रूपम्, बहुवचने चितवन्त्यः चितवन्तः इति पुल्लिंगे, चितवत्यः इति स्त्रीलिंगे। अतः जनाः शर्मवर्यं नायकत्वेन चितवन्तः। छात्राः सर्वे मिलित्वा रमेशं कक्षा प्रमुखत्वेन चितवन्तः। चयितवन्तः न चितवन्तः इति प्रयोगः करणीयः। अग्रिमं वाक्यं कश्चन निद्रां कृतवान् आसीत्। मध्यरात्रे सः जागृतः जातः। मध्यरात्रे जागृतः जातः। जागृतः इति अपशब्दः। जागरितः इति प्रयोक्तव्यं। जागरितः। जागृ निद्राक्षये इति धातुः। निद्राक्षयार्थकः जागृ धातुः सेट् अस्ति। तस्मात् क्तप्रत्यये सति इडागमे जागरितः इति रूपं, न तु जागृतः इति। वयं किं कुर्मः? यत्र अनिट् धातुः अस्ति तत्र इट् सहितं रूपं वदामः। यत्र सेट् धातुः अस्ति तत्र इड् रहितं रूपं वदामः कदाचित्। एतद्विषये जागरूकता वोढव्या। जागृ निद्राक्षये इति धातुः सेट् अस्ति। अतः क्तप्रत्यये सति जागरितः इति इकारसहितं रूपं प्रयोक्तव्यं, न तु जागृतः इति। तस्मिन् पृष्ठे अन्तिमं वाक्यं परिशीलनाय। अयि सुहृदः उत्तिष्ठत जाग्रत कार्याय गच्छत।
उत्तिष्ठत जाग्रत कार्यं कर्तुं गच्छत यूयम् इति अध्याहारः। किन्तु अत्र जाग्रत इति न वक्तव्यम्। जागृत जागृत स्वरवर्णः यः अस्ति ऋकारः तत्सहितः जागृत इति प्रयोक्तव्यम्। जाग्रत इति रूपम् असाधु। जाग्रत इति रूपम् असाधु। लोटः मध्यमपुरुष बहुवचनम् अत्र विवक्ष्यते। यूयं सर्वेपि लोट लकारे मध्यमपुरुषे बहुवचन रूपम् अत्र अपेक्षते। जागृधातोः लोटी मध्यमपुरुष बहुवचने जागृत इति रूपम्। रेफ विशिष्टं रूपं तो भ्रान्त्या प्रयुज्यते। तदा केचन झटिति प्रसिद्धं वाक्यं स्मरन्ति। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत। यद्वाक्यं विवेकानन्दः पुनरुच्चार्य स्मारितवान् आसीत् तद्वाक्यम् एते स्मरन्ति। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत। तत्र जाग्रत इति प्रयोगः अस्ति खलु इति प्रश्नं कुर्युः। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत इत्यस्मिन् वाक्ये जाग्रत इति रेफ विशिष्टं रूपं दृश्यते। सत्यम्, अत्र जाग्रत इत्येव दृश्यते, न तु जागृत इति। तच्च कठोपनिषदः वाक्यं। स्वामी विवेकानन्दः कठोपनिषदः तद्वाक्यं पुनरुच्चारितवान् आसीत्। छान्दसत्वात् तस्य तत्र साधुता। एषः प्रयोगः छान्दसः प्रयोगः। अतः तत्र दोषः अस्ति इति वक्तुम् अस्माकम् अधिकारः नास्ति। शिष्टप्रयोगः सः अस्ति, आर्षप्रयोगः अस्ति। अतः स च प्रयोगः योग्यः एव। वयं तु लौकिकाः स्मः। लौकिकप्रयोगः तु जागृत इत्येव। अतः यदि वयं तदेव वाक्यं गृहीत्वा सामान्यान् कार्यकर्तॄन् उद्दिश्य वदेम, यूयं सर्वेपि उत्तिष्ठत सर्वेपि जागृत इत्येव अस्माभिः वक्तव्यं, न तु जाग्रत इति। अग्रिमं पृष्ठं प्रथमं वाक्यमस्ति। सः अपक्तं शाकम् एव खादति। वयं सर्वेपि शाकं खादामः एव। प्रायः बहवः शाकम् आनीय पक्वं कृत्वा अनन्तरं खादन्ति। अयं कश्चित् अस्ति, सः अपक्तं शाकम् एव खादति। अपक्तम् अपक्तम् इति असाधु। अपक्वम् इति प्रयोक्तव्यम्। अपक्तं न अपक्वम् इति रूपं प्रयोक्तव्यम्। पाकार्थकस्य पच धातुः डु पचश् पाके इति धातुः अस्ति। तस्य धातोः कृतप् प्रत्यये पचो वः इति सूत्रेण निष्ठा तकारस्य वकारः। निष्ठा कृतप् प्रत्ययः अस्ति, निष्ठा प्रत्ययः अस्ति। तस्य तकारस्य वकारः भवति पक्वः इति रूपं भवति। वकार प्राप्तिः न विकल्पेन नित्यः सः। अतः पक्तः इति रूपं न भवति। पक्वः इत्येव प्रयोक्तव्यम्। किन्तु एषोऽपि प्रयोगः बहूनां मुखात् श्रूयते।
पतिः पत्नीं पृच्छति पाकं कृतवती वा इति शब्दद्वयं योजयित्वा पक्तवती वा इति पृच्छति। पाचकम् उद्दिश्य भवान् पक्तवान् वा पक्तः वा ओदनं पक्तं किम् एतादृशप्रयोगं कुर्मः। किन्तु पक्तः पक्तवान् इति न भवति, पक्वः पक्ववान् इत्येव रूपं भवति। यदा एषः शब्दः उच्यते तदा मया कश्चन प्रसङ्गः स्मर्यते। कथा संस्कृतभाषायाम् एकं काव्यमस्ति, पाणिनीयचरितम् इत्येव एकं काव्यमस्ति। रामभद्रदीक्षितः इति क्षन्तव्यं, पतञ्जलिचरितम् इति काव्यस्य नाम, पतञ्जलिचरितम्। तस्य काव्यस्य कर्ता अस्ति रामभद्रदीक्षितः इति। तस्मिन् काव्ये एकः प्रसङ्गः एवमस्ति। केनचित् कारणेन, अहं तत्सर्वम् अधिकं न विवृणोमि, पतञ्जलिः स्वशिष्याय शापं ददाति, भवान् ब्रह्मराक्षसः भवतु इति। शापस्य निवृत्तिः कदा भवति इति यदा शिष्यः वदति तदा पतञ्जलिः वदति, भवान् योग्यं शिष्यं चित्वा तं महाभाष्यं पाठयतु। अहं भवन्तं यद् महाभाष्यं पाठितवान् तद् महाभाष्यं योग्यं शिष्यं प्रति पाठयतु, तदनन्तरं भवतः शापनिवृत्तिः भवति इत्युक्तवान्। तदर्थं सः शिष्यः ग्रामात् बहिः कस्मिंश्चित् वृक्षे ब्रह्मराक्षसरूपेण वासं कुर्वन् आसीत्। तेन मार्गेण यः यः आगच्छति तस्य भाषाज्ञानं परीक्षितुं सः इच्छति। योग्याय महाभाष्यं पाठनीयं, योग्यः कः अस्ति इति परीक्षितुं सः एकैकस्यापि भाषाज्ञानपरीक्षां करोति। मार्गमध्ये स्थित्वा सः एकैकमपि पृच्छति। प्रश्नं पृच्छामि, उत्तरं वक्तव्यं। कः प्रश्नः इति चेत् पच धातोः क्तप्रत्यये सति किं रूपम् इति। सामान्यतः जनाः चिन्तयन्ति पचति कृता पक्तः अथवा पक्तम् इति रूपम्। पक्तम् इत्युक्तवान् एतद् अशुद्धम् इत्युक्त्वा यः अशुद्धं रूपं वदति तं सः गिलति, नाशयति, मारयति। पुनः अन्यः आगच्छति, तमपि तमेव प्रश्नं पृच्छति, पच धातोः क्तप्रत्यये किं रूपम् इति। अन्यः कश्चित् पाचितः इत्युक्तवान्, पक्तः न पाचितः इति। अत्रापि अशुद्धिः, तमपि सः खादितवान्। एवं यः यः आगच्छति तं सर्वमुद्दिश्य एवमेव प्रश्नं कुर्वन् आसीत्। मध्ये चन्द्रगुप्तनामकः कश्चन युवा आगतवान्। तमुद्दिश्य एषः प्रश्नं कृतवान्, पच धातोः क्तप्रत्यये सति किं रूपम्। सः उक्तवान् पक्वः इति उक्तवान्। तदा एतस्य महान् सन्तोषः अभवत्। तं गृहीत्वा तम् उपवेश्य षण्मासाभ्यन्तरे तं सम्पूर्णं महाभाष्यं पाठितवान्। तस्य शापनिवृत्तिः जाता इति एषा कथा पतञ्जलिचरितम् इति काव्ये अस्ति। किमर्थं स्मारयन् अस्मि इति चेत्, वयं यदि पक्तः पक्तवान् इति वदेम ब्रह्मराक्षसः अस्मान् खादेत्। जागरूकाः भवेम। पक्वः पक्ववान्, पक्वा पक्ववती इत्येव रूपाणि अस्माभिः प्रयोक्तव्यानि। साधु। अग्रिमं वाक्यं परिशीलयामः। अग्रिमं वाक्यमस्ति,
स्पर्धायाम् अहं प्रतिस्पर्धिनं जितः। मम अन्यस्य कस्यचित् मध्ये, द्वयोः मध्ये स्पर्धा जाता। तदा सः वदन् अस्ति स्पर्धायाम् अहं प्रतिस्पर्धिनं जितः इति वदन् अस्ति। तत्रापि दोषः अस्ति, जितवान् इति प्रयोक्तव्यम्। किमर्थम् इति चेत् अत्र अहं जयं प्राप्तवान् इत्यर्थः अपेक्षितः। स च अर्थः जितः इत्यनेन न प्राप्यते, तद्विरुद्धः अर्थः प्राप्यते। प्रत्युत पराजयं प्राप्तवान् इत्यर्थः प्राप्यते। अहं स्पर्धायाम् अहं जितः इति वदामि चेत् कः अर्थः? स्पर्धायाम् अहं पराजितः। जयं कः प्राप्तवान्? मम प्रतिस्पर्धी यः अस्ति सः एव प्राप्तवान् इति अर्थः प्राप्तः भवति। किं सः अर्थः अत्र अपेक्षितः अस्ति? नास्ति। तर्हि किञ्चित् चिन्तनं कुर्मः। जि धातुद्वयम् अस्ति। जि जये इत्येकः धातुः, तथैव जि अभिभवे इति अन्यः धातुः अस्ति। जि धातुद्वयम् अस्ति। एकः जयार्थकः, अपरः अभिभवार्थकः। जयः नाम सर्वोत्कर्षेण स्थितिः। जयः नाम युद्धं कृत्वा तं पातयित्वा एषः जयं प्राप्तवान् सः अर्थः न। अत्र जि जये इति धातोः जय शब्दस्य अर्थः अस्ति सर्वोत्कर्षेण स्थितिः इत्यर्थः। जयार्थकः जि धातुः अकर्मकः, सः कर्तरिक्तप्रत्ययम् अर्हति। तदा जितः नाम सर्वोत्कर्षेण स्थितवान् इति अर्थः भवति। अन्यानि वाक्यानि वयं स्मरामः। जयतु इति वदामः। जयतु जयतु संस्कृतभाषा। वयं घोषवाक्यरूपेण एतद् वाक्यं वदामः एव। जयतु जयतु संस्कृतभाषा। कः अर्थः? संस्कृतभाषा गत्वा अन्येन सह युद्धं कृत्वा तं पराजितं करोति इति अर्थः वा? नैव। सर्वोत्कर्षतया विराजताम् इत्यर्थः। यद्यपि जयतु इति जि धातुरेव, किन्तु एषः अस्ति जि जयार्थकः धातुः। नाम सर्वोत्कर्षेण तिष्ठतु, संस्कृतं सर्वेषाम् अपेक्षया उत्कृष्टस्थितौ तिष्ठतु इत्येव अर्थः। अतः इदानीम् एतद् वाक्यं स्वीकुर्मः चेत् स्पर्धायाम् अहं जितः इति वाक्यं स्वीकुर्मः चेत् स च अर्थः अत्र न अभिप्रेतः। अहं प्रतिस्पर्धिनं जितः इति वदन् अस्ति। अत्र जितः इत्यस्य सः अर्थः सर्वोत्कर्षेण स्थितः इति अर्थः न अभिप्रेतः। अतः एव प्रतिस्पर्धिनम् इति कर्मणः निर्देशः कृतः आवरणे। उदाहरणवाक्यं यदस्ति तत्र स्पर्धायाम् अहं प्रतिस्पर्धिनं जितः। स्पष्टप्रतिपत्तिनिमित्तं प्रतिस्पर्धी शब्दः अपि अत्र प्रयुक्तः अस्ति, आवरणे प्रयुक्तः अस्ति, तस्य शब्दस्य द्वितीया विभक्तिः अपि प्रयुक्ता अस्ति। स्पर्धायाम् अहं प्रतिस्पर्धिनं जितः इति। किन्तु अत्र वस्तुतः अन्यः नाम अभिभवार्थकः जि धातुः अपेक्षितः। प्रतिस्पर्धिनं कर्म, कर्मणः द्वितीया विभक्तिः,
भवेत् इत्युक्ते सकर्मकः धातुः भवेत्। जि अभिभवे इति धातुः सकर्मकः धातुः अस्ति। अभिभवार्थकः जि धातुः सकर्मकः। सः कर्तरिक्तप्रत्ययं न प्राप्नोति, अपितु कर्मणि एव। कर्तरि कृतवत् प्रत्ययः, सर्वेषामपि कृतप्रत्ययः भवति, किन्तु कर्तरि केषाञ्चिदेव भवति। कृतवत् प्रत्ययः सर्वेषामपि कर्तरि भवति एव। अत्र अभिभवार्थकः जि धातुः अस्ति, सः कर्तरिक्तप्रत्ययं न प्राप्नोति, अपि तु कर्मणि एव। कर्तरि कृतवत् प्रत्ययः प्रयोक्तव्यः। यदि एतदेव वाक्यं स्पर्धायाम् अहं प्रतिस्पर्धिनं जितवान् इति प्रयुक्तं स्यात्, अपेक्षितः अर्थः एव सिद्धः स्यात्। अतः कर्तरिक्तवत् प्रत्ययः प्रयोक्तव्यः। अतः अहं प्रतिस्पर्धिनं जितवान् इति वाक्यविन्यासः उचितः। अहं जितः इत्यत्र कर्मणि क्तप्रत्ययः इत्यतः तस्य वाक्यस्य कर्ता स्यात् अन्येन इति पदेन बोध्यः। अहं जितः इति वदामि चेत् कर्ता कः? अपरः कश्चन। गोविन्देन अहं जितः, शत्रुणा अहं जितः, तस्य शब्दस्य प्रयोगः कृतः नास्ति, अध्याहारः करणीयः भविष्यति। अन्येन इति पदेन बोध्यः। तदा च अन्येन अहं जितः तन्नाम अहं पराजयं प्राप्तवान् इत्यर्थस्य प्रतीतिः भवति, किन्तु तदत्र इष्टं नास्ति। अतः कथं प्रयोगः करणीयः इति चेत् स्पर्धायाम् अहं प्रतिस्पर्धिनं जितवान्। स्मरामः, यत्र यत्र एतादृशः प्रयोगः क्रियते वयं स्मृत्वा कृतवत् प्रत्ययान्तस्य प्रयोगमेव कुर्मः। अहं स्पर्धार्थं गतवान् आसं, तत्र अहं जितवान्। कर्तरि प्रयोगः कृतवत् प्रयोगः, तदा दोषः न भवति। कर्मणि प्रयोगं कुर्मः चेत् कश्चन क्लेशः अस्ति। तस्मात् कारणात् कर्तरि प्रयोगकरणं कृतवत् प्रत्ययस्य प्रयोगः इत्यनेन दोषस्य परिहारः भवितुमर्हति। अन्तिमं वाक्यम् अस्मिन् पृष्ठे। सः मित्रगृहे द्वित्राणि दिनानि उषितुम् इष्टवान्। द्वित्राणि दिनानि मित्रस्य गृहे उषितुम् इष्टवान्। उषितुम् इति अपशब्दः। वासं कर्तुम् इत्यर्थे वयं किं वदामः? उषितुम् इति वदामः, किन्तु उषितुम् इति अपशब्दः। वस्तुम् इति प्रयोक्तव्यं। वस्तुम् निवासार्थकस्य वसधातोः वसनिवासे इति धातुः। निवासार्थकस्य वसधातोः अकिति न संप्रसारणं। कित् सहितः प्रत्ययः अस्ति चेत् तदा संप्रसारणं भवति। वकारः उकारः भवति, वस इत्यस्ति तद् उस इति भवति अनन्तरं, किन्तु अकिति न संप्रसारणम्। तुमुनुतु न कित् इत्युक्ते क्त्वा अस्ति, क्त्वा प्रत्ययः अस्ति, कित् अस्ति, ककारः इत् अस्ति तत्र। तुमुन् अस्ति, एतद् कित् नास्ति, तुमुन् तत्र ककारः नास्ति। अतः तुमुनुतु न कित्। संप्रसारण विधायकं सूत्रं तु वचि स्वपि यजादीनां किति इति सूत्रम्। इति यजादयः नवधातवः सन्ति। ते च यजिः, वपिः, वहिः चैव वसिः, वेन्, व्येन् इत्यपि। ह्वेन्, वदि, श्वयतिश्चेति
यजाद्याः स्युः इमे नव नव धातवः के दर्शितमस्ति। उषितुम् इति प्रयोगः उषित्वा इत्यादीन् अनुकुर्वद्भिः क्रियते प्रायः। उषित्वा इति भवति, किमर्थम्? उषित्वा इत्यत्र क्त्वा प्रत्ययः, क्त्वा प्रथमं ककारः अस्ति, अतः कित् अस्ति, तस्मात् कारणात् सम्प्रसारणमस्ति। सम्प्रसारणं नाम वकारस्य उकारः आयाति, अतः उषित्वा इति भवत्येव। अहं बेङ्गळूरुनगरं गत्वा 5 दिनानि उषित्वा आगच्छामि। उषित्वा उषित्वा इति बहुवारं श्रुतमस्ति। तत् श्रुत्वा वयं किं वदामः? तुम् प्रत्यये कृते सत्यपि उषितुम् इति कदाचित् वदेम, किन्तु तथा न वक्तव्यम्। उषितुम् इति प्रयोगः उषित्वा इत्यादीन् अनुकुर्वद्भिः अस्माभिः क्रियते प्रायः। उषित्वा इत्यत्र तु कित्वात् सम्प्रसारणम्, तुमुनि च अकित्वात् सम्प्रसारणाभावः। तुमुन्निति प्रत्ययः यः अस्ति सः अकित् नाम ककारः तत्र नास्ति। ककारः भवति, तस्य इत् भवति चेत् कित् इति। यथा क्त्वा इत्यत्र आरम्भे ककारः अस्ति, तस्य इत् भवति, कित् तत्। तुमुन् इत्यत्र ककारः नास्ति, इत् अपि न भवति, तस्मात् कारणात् सम्प्रसारणं नास्ति। सम्प्रसारणं नाम वकारस्य उकारः आगच्छति चेत् सम्प्रसारणं तद् नास्ति इति कारणतः रूपं तु भवति वस्तुम् इत्येव। एतावता अद्यतनं पाठं समापयामि। पुनः मिलामः। नमो नमः।